शिक्षापाठे अन्यः मुख्यः विषयः अस्ति अन्वयरचना इति। वयं परिचयपाठे श्लोकस्य पदविभागम्, अन्वयार्थं, तात्पर्यं च ज्ञातवन्तः स्मः। शिक्षापाठेषु श्लोकानाम् अन्वयरचना कथं करणीया इति इदानीं जानीमः। श्लोकः वा भवतु, यत्किञ्चित् गद्यं वा भवतु, आदौ अस्माभिः क्रियापदं किमिति ज्ञातव्यं। क्रियापदं ज्ञात्वा अनन्तरं तद् क्रियापदम् उद्दिश्य पुनः पुनः प्रश्नकरणेन कर्ता कः, कर्म किम् इत्यादिकं ज्ञातव्यम्। एवं ज्ञात्वा कर्तृपदस्य, कर्मपदस्य, तेषां विशेषणानां च क्रमशः योजनेन एव अन्वयः अस्माभिः प्राप्तव्यः। एवं करणमेव अन्वयरचनम् इति उच्यते। एषः अन्वयरचनक्रमः सम्यक् ज्ञातः चेदेव वयं श्लोकस्य समीचीनम् अर्थं ज्ञातुं शक्नुमः, येन तात्पर्यमपि सम्यक् अवगन्तुं शक्नुमः। संस्कृतभाषायां वाक्ये क्रियापदं यत्र कुत्रापि भवितुमर्हति इति वयं जानीमः एव। आरम्भे भवितुमर्हति, मध्ये भवितुमर्हति, अन्ते वा भवितुमर्हति। तथापि अस्माभिः क्रियापदम् अन्विष्य तदुद्दिश्य प्रश्नाः करणीयाः। वयमिदानीं कानिचित् वाक्यानि परिशीलयामः। यथा रामः विद्यालयं गच्छति इति एकं वाक्यमस्ति। अत्र तु गच्छति इति क्रियापदम् अन्ते एव अस्ति, अतः अस्माकं क्लेशः नास्ति। तथापि गच्छति इति क्रियापदम् इति प्रथमं जानीमः। तत् क्रियापदम् उद्दिश्य अस्माभिः प्रश्नः करणीयः। गच्छति, कः गच्छति? उत्तरं प्राप्यते रामः गच्छति। अतः रामः इति यदस्ति एतदस्ति कर्तृपदम्। पुनः कं गच्छति इति पुनः प्रश्नं कुर्मः। तस्य उत्तरं तु प्राप्यते विद्यालयं गच्छति इति। अतः विद्यालयम् इति तु कर्मपदम् अस्ति। तन्नाम क्रियापदम् एकवचनान्तम् अस्ति चेत् तस्याः क्रियायाः कर्ता कः इति ज्ञातव्यं चेत् कः इति प्रश्नः करणीयः। यथा रामः गच्छति, कः? रामः। गमनकर्ता रामः, अतः रामः इति कर्तृपदम्। कः इति प्रश्नकरणेन यत् उत्तरं लभ्यते सः एव कर्ता इति वक्तुं शक्नुमः। एवमेव क्रियापदम् उद्दिश्य कम् इति प्रश्नकरणेन यत् उत्तरं लभ्यते तदेव कर्मपदम्। यथा रामः विद्यालयं गच्छति, कं गच्छति? विद्यालयं गच्छति, अतः विद्यालयम् इति कर्मपदम्। किन्तु कर्मपदं पुल्लिङ्गमेव भवेत् इति नियमः नास्ति। यदि पुल्लिङ्गमस्ति कम् इति प्रश्नः करणीयः। यथा विद्यालयं गच्छति, कं गच्छति? विद्यालयं गच्छति। यदि रामः पाठशालां गच्छति इति वाक्यमस्ति तदा अस्माभिः प्रश्नः करणीयः रामः कां गच्छति? एवमेव रामः वनं गच्छति। नपुंसकलिङ्गशब्दस्य प्रयोगः कृतः अस्ति चेत् प्रश्नसमये रामः किं गच्छति इति प्रश्नः करणीयः। तन्नाम कं, कां, किम् इति रूपाणि, द्वितीयाविभक्त्यन्तरूपाणि यानि सन्ति तानि उपयुज्य प्रश्नः अस्माभिः करणीयः। एवं प्रश्नकरणेन अस्माभिः कर्मपदं किमिति ज्ञातव्यम्। द्वितीयम् उदाहरणं पश्यामः। बालकः फलं खादति। अत्र क्रियापदं तु खादति इति। कः खादति? बालकः, अतः बालकः इति कर्तृपदम्।
किं खादति? फलं खादति। अतः फलम् इति कर्मपदम्। अग्रिमं वाक्यमस्ति सः वृक्षौ पश्यति। अस्मिन् वाक्ये पश्यति इति क्रियापदम्। तत् क्रियापदम् उद्दिश्य कः पश्यति इति प्रश्नं कुर्मः। उत्तरं तु प्राप्यते सः पश्यति। अतः सः इति कर्तृपदम्। कर्मपदविषये प्रश्नकरणसमये अत्र किञ्चित् सावधानम् आश्रयणीयम्। अत्र प्रश्नः अस्ति कौ पश्यति? उत्तरमस्ति वृक्षौ पश्यति। किमर्थं कौ इति प्रश्नः कृतः अस्ति इति चेत् वृक्षौ पश्यति। वृक्षौ इत्यत्र द्विवचनम् अस्ति। अतः प्रश्नकरणसमयेपि अस्माभिः कौ पश्यति इति प्रश्नः करणीयः। तस्य उत्तरं यत् प्राप्यते तदेव कर्मपदम्। अतः अत्र वृक्षौ इति कर्मपदम्। अनन्तरवाक्यमस्ति वृषभौ भारं वहतः। अत्र वहतः इति क्रियापदमस्ति। स्मरणीयमस्माभिः वहतः इति द्विवचनम् अस्ति। अतः प्रश्नकरणसमयेपि कौ वहतः इति प्रश्नः करणीयः। तस्य उत्तरं भवति वृषभौ इति। अतः अस्मिन् वाक्ये वृषभौ इति कर्तृपदम्। कं वहतः? भारं वहतः। अतः भारम् इति कर्मपदम्। अन्यत् वाक्यं परिशीलयामः। जनाः कार्यं कुर्वन्ति। अत्र क्रियापदं किम् अस्ति? कुर्वन्ति इति क्रियापदम्। कुर्वन्ति इति बहुवचनरूपमस्ति, वयं जानीमः। अतः प्रश्नकरणसमयेपि के कुर्वन्ति इति प्रश्नः करणीयः। उत्तरं तु जनाः। अतः जनाः इति कर्तृपदम् अस्ति। किं कुर्वन्ति? कार्यं कुर्वन्ति। कार्यम् इति कर्मपदम्। अध्यापिका छात्रान् बोधयति। अस्मिन् वाक्ये बोधयति इति क्रियापदम् अस्ति। अत्र अध्यापिका बोधयति, अध्यापकः न। अध्यापिका इति स्त्रीलिङ्गशब्दः अस्ति। अतः प्रश्नकरणसमयेपि का बोधयति इति प्रश्नः करणीयः। उत्तरं तु अध्यापिका इत्यस्ति। अतः अध्यापिका इति कर्तृपदम्। कान् बोधयति? छात्रान् बोधयति। अत्र छात्रान् इति उत्तरं बहुवचनान्तमस्ति। अतः प्रश्नकरणसमयेपि कान् बोधयति इति प्रश्नः करणीयः। छात्रान् इति उत्तरं प्राप्यते। छात्रान् इति कर्मपदम्। वाक्ये कर्तृपदं, कर्मपदं, क्रियापदम् इति त्रीणि एव भवन्ति इति वक्तुं न शक्यते। अन्यानि अपि भवितुमर्हन्ति। व्याकरणपरिभाषायां वक्तव्यं चेत् सर्वाणि अपि कारकाणि भवितुमर्हन्ति। अन्यानि सन्ति चेत् कथम् अस्माभिः प्रश्नः करणीयः? तदर्थम् एकं विशिष्टम् उदाहरणं परिशीलयामः। एतद् वाक्यमस्ति धनिकः धेनुं हस्तेन निर्धनाय गोष्ठात् गङ्गातीरे ददाति। दीर्घम् एकं वाक्यमस्ति। सावधानं परिशीलयामः। अस्मिन् वाक्ये ददाति इति क्रियापदमस्ति। कः ददाति? धनिकः ददाति। अतः धनिकः इति कर्तृपदम्। कां ददाति? धेनुं ददाति। धेनुः इति स्त्रीलिङ्गशब्दः अस्ति। अतः प्रश्नकरणसमये कां ददाति इति प्रश्नः कृतः अस्ति। अनन्तरं केन ददाति?
धनिकः हस्तेन ददाति, धेनुं सः हस्तेन ददाति, हस्तेन इति उत्तरमस्ति। प्रश्नः कथं करणीयः? केन ददाति। अग्रे कस्मै ददाति? निर्धनाय ददाति, निर्धनाय। अत्र चतुर्थी विभक्तेः प्रयोगः अस्ति, निर्धनाय ददाति। अतः प्रश्नः अपि कस्मै ददाति इति कृतः अस्ति। अग्रे तु कस्मात् ददाति, गोष्ठात् ददाति इति उत्तरं। गोष्ठात् इति पञ्चमी विभक्त्यन्तं रूपमस्ति, अतः प्रश्नः अपि कस्मात् ददाति। अन्ते तु गङ्गातीरे ददाति सः, प्रश्नः कुत्र ददाति? गङ्गातीरे ददाति। एवं एतस्मिन् दीर्घे वाक्ये प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः, चतुर्थी विभक्तिः, पञ्चमी विभक्तिः, सप्तमी विभक्तिः चेति सर्वाः विभक्तयः, षष्ठी विभक्तिः प्रयुक्ता नास्ति, अन्याः सर्वाः विभक्तयः प्रयुक्ताः सन्ति। ततः अग्रे वाक्यद्वयं वदामि। बालकः लेखनीं क्रीतवान् इति प्रथमं वाक्यम्। उत्तमः बालकः बहुमूल्यां लेखनीं क्रीतवान्, एतत् द्वितीयं वाक्यम्। द्वितीये वाक्ये कर्तृपदस्य अपि विशेषणमस्ति, कर्मपदस्य अपि विशेषणम् अस्ति। अन्वयरचनावसरे अस्माभिः विशेषणं ज्ञातव्यं चेत् कीदृश इति योजयित्वा प्रयोगः करणीयः। प्रश्नकरणसमये कीदृशः बालकः इति प्रश्नं पृच्छामः चेत् बालकस्य विशेषणं प्राप्यते। ईदृशवाक्यानाम् अन्वयरचनावसरे कर्तृपदम् उद्दिश्य कीदृशः, कीदृशी, कीदृशम् इति प्रश्नकरणेन कर्तुः विशेषणं प्राप्यते। एवमेव कर्मपदम् उद्दिश्य कीदृशं, कीदृशीं, कीदृशम् इति प्रश्नकरणेन कर्मपदस्य विशेषणं प्राप्तुं शक्यते। एतम् अंशं मनसि निधाय उपरितनस्य वाक्यस्य अन्वयरचनां पुनः कुर्मः। वाक्यमस्ति उत्तमः बालकः बहुमूल्यां लेखनीं क्रीतवान् इति। अत्र क्रियापदं तु अस्ति क्रीतवान् इति। कः क्रीतवान्? बालकः क्रीतवान्। बालकः इति कर्तृपदं। बालकम् उद्दिश्य कीदृशः बालकः इति प्रश्नकरणेन उत्तमः बालकः इति उत्तरं प्राप्यते। अतः उत्तमः इति विशेषणमपि प्राप्यते। अनन्तरम् उत्तमः बालकः कां क्रीतवान्? लेखनीं क्रीतवान्। लेखनी इति कर्मपदं। तत् कर्मपदम् उद्दिश्य पुनः कीदृशीं लेखनीं क्रीतवान् इति प्रश्नं पृच्छामः चेत् बहुमूल्यां लेखनीं क्रीतवान् इति प्राप्यते। अतः कर्तृपदम् उद्दिश्य कः, का, किम् इति प्रश्नकरणेन कर्तृपदस्य विशेषणं प्राप्यते। कर्मपदम् उद्दिश्य कां, कं, किम् इति प्रश्नकरणेन कर्मपदस्यापि विशेषणं प्राप्यते। वाक्ये कर्तृपदं, कर्मपदं, क्रियापदं, कर्तुः विशेषणं, कर्मणः विशेषणम् एतदतिरिच्यापि अन्यानि अपि पदानि भवितुम् अर्हन्ति। यथा एतद्वाक्यं पश्यामः। बालकः पाठं पठित्वा शीघ्रं विद्यालयम् अगच्छत्। अत्र शीघ्रम् इति एकम् अव्ययमस्ति। एतद्
क्रियाविशेषणम् अस्ति। तथैव पठित्वा इति क्त्वा प्रत्ययान्तं रूपम् अस्ति। एतादृशानि पदानि सन्ति चेत् अन्वयरचनायां किं कर्तव्यं? पश्यामः। एतस्य वाक्यस्य अन्वयरचना एवं भवति। अगच्छत् क्रियापदमस्ति। कः अगच्छत्? बालकः अगच्छत्। कम् अगच्छत्? विद्यालयम् अगच्छत्। विद्यालयं सः शीघ्रम् अगच्छत्। शीघ्रम् इति तु क्रियाविशेषणमस्ति। क्रियाविशेषणमस्ति चेत् कथम् इति उपयोगं कृत्वा प्रश्नः करणीयः। कथम् अगच्छत्? शीघ्रम् अगच्छत्। तथैव पाठं पठित्वा शीघ्रम् अगच्छत् इत्यस्ति। पाठं पठित्वा एतादृशप्रसङ्गे किं करणीयं? किं कृत्वा अगच्छत् इति प्रश्नः करणीयः। उत्तरं भवति पठित्वा अगच्छत्। पुनः प्रश्नः करणीयः, कं पठित्वा अगच्छत्? उत्तरं तु प्राप्यते पाठं पठित्वा अगच्छत्। सम्पूर्णस्य वाक्यस्य अन्वयरचना अनेन क्रमेण करणीया भवति। एतावत्पर्यन्तं वयम् अन्वयरचनावसरे के अंशाः मनसि स्थापनीयाः इति ज्ञातवन्तः। इदानीम् एतान् अंशान् मनसि निधाय एकस्य श्लोकस्य अन्वयरचनां कुर्मः वयं। प्रसिद्धम् एकं सुभाषितम् एवमस्ति। परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरम्। अस्मिन् सुभाषिते वस्तुतः 4 वाक्यानि सन्ति। कथम् इति चेत् परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थम् इदं शरीरम्। वस्तुतः चतुर्थे वाक्ये क्रियापदं नास्ति। एतादृशेषु प्रसङ्गेषु अस्माभिः किञ्चन क्रियापदं मनसि कल्पनीयम्, अध्याहारः करणीयः इति वदन्ति। अतः अस्मिन् प्रसङ्गे अस्माभिः अस्ति इति क्रियापदम् अध्याहर्तव्यम्। अतः एतस्मिन् सुभाषिते 4 वाक्यानि सिद्धानि भवन्ति। श्लोकस्य अन्वयरचनावसरे अस्माभिः आरम्भे तत्र कानि कानि क्रियापदानि सन्ति इति ज्ञातव्यम्। अनन्तरम् एकैकं क्रियापदम् उद्दिश्य प्रश्नः करणीयः। वस्तुतः श्लोके यावन्ति क्रियापदानि भवन्ति तावन्ति वाक्यानि सिद्धानि भवन्ति। पूर्वोक्ते सुभाषिते 3 क्रियापदानि तु दृश्यन्ते एव। 4थं क्रियापदम् अस्ति इति अस्माभिः अध्याहर्तव्यम्। अतः आहत्य 4 वाक्यानि सिद्धानि भवन्ति। अत्र प्रत्येकं क्रियापदम् उद्दिश्य प्रश्नः करणीयः। अतः अस्य सुभाषितस्य अन्वयरचना एवं भवति। प्रथमं तु परोपकाराय वृक्षाः फलन्ति इति एकं वाक्यम्। अत्र फलन्ति इति क्रियापदं। के फलन्ति? उत्तरं लभ्यते वृक्षाः फलन्ति। अनन्तरं किमर्थं फलन्ति इति प्रश्नः करणीयः। उत्तरं तु प्राप्यते परोपकाराय फलन्ति। द्वितीयं वाक्यमस्ति परोपकाराय नद्यः वहन्ति इति वाक्यम्। अत्र वहन्ति इति क्रियापदं।
काः वहन्ति। अत्र नद्यः इति स्त्रीलिङ्गशब्दः अस्ति, अतः प्रश्नकरणेपि काः इति स्त्रीलिङ्गशब्दस्य प्रयोगः कृतः अस्ति। काः वहन्ति, नद्यः वहन्ति। किमर्थं वहन्ति? परोपकाराय नद्यः वहन्ति। किमर्थं वहन्ति? परोपकाराय वहन्ति इति द्वितीयं वाक्यं। तृतीयवाक्यमस्ति परोपकाराय गावः दुहन्ति। अत्र दुहन्ति इति क्रियापदं। काः दुहन्ति? गावः दुहन्ति। किमर्थं दुहन्ति? परोपकाराय दुहन्ति इति तृतीयं वाक्यं। चतुर्थे वाक्ये यथा आरम्भे उक्तमस्ति, क्रियापदं यद्यपि न दृश्यते किन्तु अस्ति इति क्रियापदम् अस्माभिः अध्याहर्तव्यं। किम् अस्ति? शरीरम् अस्ति। अत्र शरीरस्य इदम् इत्येकं विशेषणमस्ति। विशेषणमस्ति चेत् कथं प्रश्नः करणीयः इति वयं पूर्वं ज्ञातवन्तः। अतः कीदृशं शरीरम् अस्ति इति प्रश्नः करणीयः। इदं शरीरम् अस्ति। किमर्थम् अस्ति? परोपकारार्थम् अस्ति। एवं चतुर्णां वाक्यानामपि अन्वयरचना कृता अस्ति। अस्य सुभाषितस्य अर्थः अत्यन्तं स्पष्टः अस्ति इति कारणतः पुनः विवरणं न करोमि। अग्रिमम् एकं श्लोकं वयं पश्यामः। सः श्लोकः एवमस्ति। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम् इति श्लोकः अस्ति। पदविभागं कुर्मः। आरम्भे व्यासं वसिष्ठनप्तारं शक्तेः पौत्रम् अकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। अन्वयरचनाप्रसङ्गे आदौ क्रियापदं किमिति अभिज्ञातव्यम् इति उक्तम्। अस्मिन् श्लोके वन्दे इति क्रियापदम् अस्ति इति वयं ज्ञातवन्तः। वस्तुतः द्वितीयं सोपानं भवति समानविभक्त्यन्तपदानि एकत्र आनेतव्यानि भवन्ति। प्रथमाविभक्त्यन्तपदानि सन्ति चेत् तानि एकत्र आनेतव्यानि। द्वितीयाविभक्त्यन्तपदानि सन्ति चेत् तानि एकत्र आनेतव्यानि भवन्ति। एतदेव वाक्यविश्लेषणम् इत्युच्यते। अत्र पश्यन्तु, द्वितीयान्तपदानि बहूनि सन्ति। यथा व्यासं वसिष्ठनप्तारं पौत्रम् अकल्मषं पराशरात्मजं शुकतातं तपोनिधिम्। सर्वत्रापि द्वितीया विभक्तिः दृश्यते। तानि सर्वाणि एकत्र आनेतव्यानि। ततः पूर्वोक्तप्रकारेण पुनः पुनः प्रश्नकरणेन अन्वयरचना अस्माभिः प्राप्तव्या। यथा अस्मिन् श्लोके वन्दे इति क्रियापदम् अस्ति। कः वन्दनं करोति इत्युक्ते अहमेव करोमि, अहं वन्दे इति उत्तरं भवति। कं वन्दे? व्यासं वन्दे। व्यासस्य कानिचित् विशेषणानि अत्र सन्ति। अतः कीदृशं व्यासं वन्दे इति प्रश्नः करणीयः। उत्तरमस्ति वसिष्ठनप्तारं व्यासं वन्दे। भगवान् व्यासमहर्षिः वसिष्ठस्य नप्ता, पुत्रस्य पुत्रः पौत्रः, पौत्रस्य पुत्रः नप्ता इत्युच्यते। व्यासः वसिष्ठस्य नप्ता अस्ति। अतः वसिष्ठनप्तारं व्यासं वन्दे। पुनः कीदृशं वन्दे? पौत्रं वन्दे। कस्य पौत्रम् इति प्रश्नं पृच्छामः चेत् शक्तेः पौत्रम्। अतः शक्तेः पौत्रं
वसिष्ठनप्तारं व्यासं वन्दे। पुनरपि व्यासस्य विशेषणानि सन्ति। पुनः कीदृशं वन्दे? अकल्मषं वन्दे। एकस्यैव शब्दस्य पुनः पुनः विशेषणानि सन्ति चेत् पुनः कीदृशः तो पुनः कीदृशं तथा प्रश्नः करणीयः। पुनः कीदृशं वन्दे? अकल्मषं व्यासं वन्दे। पुनः कीदृशं वन्दे? पराशरात्मजं व्यासं वन्दे। पुनः कीदृशं वन्दे? शुकतातं व्यासं वन्दे। पुनः कीदृशं वन्दे? तपोनिधिं व्यासं वन्दे। एतानि सर्वाणि अपि व्यासस्य विशेषणानि सन्ति। वसिष्ठनप्ता इति, शक्तेः पौत्रः इति, अकल्मषः इति, पराशरात्मजः इति, शुकतातः इति, तपोनिधिः इति च व्यासस्यैव विशेषणानि सन्ति। अत्र पौत्रम् इत्यस्य अन्वयः शक्तेः इत्यत्र भवति। शक्तिशब्देन सह तस्य अन्वयः भवति। अत एव प्रश्नकरणसमये पौत्रम् इत्यस्य अनन्तरं कस्य पौत्रम् इति प्रश्नः कृतः अस्ति। शक्तेः पौत्रम् इति उत्तरम् अस्ति। एतदस्माभिः स्मर्तव्यम्। एतादृशस्य अधिक अभ्यासार्थं कानिचित् वाक्यानि कांश्चित् श्लोकान् वा वयमेव लिखित्वा स्थापयित्वा स्वयमेव अभ्यासं कर्तुं शक्नुमः। यथा प्रसिद्धः अन्यः कश्चन श्लोकः अस्ति। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् इति प्रसिद्धः श्लोकः अस्ति। अत्रापि अनेनैव क्रमेण वन्दे, कं वन्दे, कीदृशं वन्दे इति पुनः पुनः प्रश्नकरणेन अन्वयरचनां वयमेव कर्तुं शक्नुमः। अवश्यं प्रयत्नं कुर्वन्तु।